श्रीमन्नारायण्यं दशकमुरु भक्तस्वरूपवर्णनं भक्तिप्रार्थना च धीनभक्ति पठन्तो नामानि प्रमदभरसिन्धौ निपतिताः स्मरन्तो रूपं ते वरद कथयन्तो गुणकथाः चरन्तो ये भक्ताः त्वयि खलु रमन्ते परममून् अहं धन्यान् मन्ये समधिगतसर्वाभिलषितान् पठन्तो नामानि पठन्तो नामानि प्रमदभर सिन्धौ निपतिताः निपतिताः स्मरन्तोरूपं ते स्मरन्तोरूपन्ते वरद कथयन्तो गुणकथाः वरद कथयन्तो गुणकथाः चरन्तो ये भक्ताः चरन्तो ये भक्ताः त्वयि खलु रमन्ते परममोन् त्वयि खलु रमन्ते परममोन् अहं धन्यान् मन्ये अहं धन्यान् मन्ये समधिगत सर्वाभिलषितान् समधिगत सर्वाभिलषितान् श्लोक ए क्लिष्टम् कष्टं तव चरणसेवारसभरेऽपि अनासक्तं चित्तम् भवति बत विष्णो कुरुदयाम् भवत्पादाम्भोज स्मरणरसिको नाम निवहान् अहं गायं गायम् कुहचन विवत्स्यामि विजने गदक्लिष्टं कष्टम् गदक्लिष्टं कष्टं तव चरणसेवारसभरेऽपि तव चरणसेवारसभरेऽपि अनासक्तं चित्तम् अनासक्तं चित्तम् भवति बत विष्णु कुरुदयाम् भवति बत विष्णु कुरुदया भवत्पादाम्भोज भवत्पादाम्भोज स्मरणरसिको नामनि वहान् स्मरणरसिको नामनि वहान् अहं गायम् गायम् अहं गायम् गायम् क्वचन विवत्स्यामि विजने क्वहचन विवत्स्यामि विजने कृपा ते जाता चेत् किमिव न हि तनुभृताम् मदीयक्लेशोघ प्रशमनदशानामकियति नाम कियती न के लो के लोकेस्मिन् अनिशमयिशोकाभिरहिता भवद्भक्ता मुक्ताः सुखगतिमसक्ता विदधते कृपा ते जाता चेत् रूपाते ते जाता चेत किमी वन ही लभ्यम तनु भृता किमी लभ्यम तनु मदीय क्लेश मदीय क्लेश प्रशमन दशा नाम की प्रशमन दशा न के लो के लोके स्मिन न के लो के लोके स्मिन अनिशमयीशो का भी रहिता अनिशमयीशो का भी रहिता भवत भक्ता मुक्ता हा भवत भक्ता मुक्ता हा सुखा गति मसक्ता विदधते ता विदधते श्लोकं मूरु मुनिप्रौढारूढा जगति खलु गूढात्मगतयः भवत्पादाम्भोज स्मरणविरुजो नारदमुखाः चरन्ति शश्वरम् सतत परिनिर्भात परचित् सदानन्दाद्वैतप्रसर परिमग्नाः किमपरम् मुनि प्रौढारूढा जगति खलु गूढात्मगतयः जगति खलु गूढात्मगतयः भोज, भवत्पादां भोज स्मरणविरुजो नारदमुखाः स्मरणविरुजो नारदमुखाः चरन्ति शस्वैरम् चरन्तिशस्वैरं सतत परिनिर्भात परचेत् सदानन्दाद्वैत सदानन्दाद्वैत प्रसर परिमग्नाः किमपरम् प्रसर किमपरम् श्लोक ऐदु भवद्भक्ति भवतु मम सैव प्रशमयेत् अशेषक्लेशौघम् न खलु हृदि सन्देहकणिका न चेत् व्यासस्योक्तिः तव च वचनं नैगमवचः भवेन्मिथ्यारथ्य पुरुषवचनप्रायमखिलम् भवद्भक्ति भवद्भक्ति भावत भवतु मम सैव प्रशमयेत् भवतु मम सैव प्रशमयेत् अशेषक्लेशौघम् अशेषक्लेशौघम् न खलु हृदि सन्देह न खलु हृदि सन्देहकणिका न चेत् व्यासस्योक्तिः न चेत् व्यासस्योक्तिः तव च वचनम् नैगमवचः तव च वचनम् वच नैगमवचः भवेन्मिथ्यारथ्य भवेन्मिथ्यारथ्या पुरुषवचनप्रायमखिलम् पुरुषवचनप्रायमखिलम् भवद्भक्तिस्तावत् प्रमुखमधुरा गुणरसात् किमप्यारूढा चेत् अखिल पुनश्चान्ते स्वान्ते विमलपरिबोधोदय मिलन् महानन्दाद्वैतं दिशति किमतः प्रार्थ्यमपरम् भवद्भक्तिस्तावत् भवद्भक्तिस्तावत् प्रमुखमधुरा प्रमुखमधुरा त्वत्कुणरसात् किमप्यारूढा चेत् किमप्यारूढा चेत् अखिल पुनश्चान्ते स्वान्ते पुनश्चान्ते स्वान्ते विमलपरिबोधोदयमिलन विमलपरिबोधोदयमिलन महानन्दाद्वैतं महानन्दाद्वैतं दिशति किमतः प्रार्थ्यमपरम् दिशति किमतः प्रार्थ्यमपरम् श्लोक ऐळु क्लेशान्मे कुरुचरणयुग्मम् धृतरसं भवत् क्षेत्रप्राप्तौ करमपि च ते पूजनविधौ भवन्मूर्त्यालोके नयनमथते पादतुलसी परिघ्राणे घ्राणम् श्रवणमपि ते चारुचरिते विधो यक्लेशान्मे विधो यक्लेशान्मे कुरुचरणयुग्मं धृतरसम् कुरु चरणयुग्मं धृतरसम् भवत्क्षेत्रप्राप्तौ भवत्क्षेत्र प्राप्त करम पिचते पूजन विध करम पिचते पूजन विध भवन भवन्मूर्त्यालोके नयनमथते पाद तुलसी नयनमथते पाद तुलसी परिघ्राणे घ्राणम् परिघ्राणे घ्राणम् श्रवणमपि ते चारुचरिते। चरिते श्रवणमपि ते चारु चरिते श्लोक एण्टु प्रभूताधिव्यादि मामकहृति त्वदीयं तद्रूपं परमसुखचिद्रूपमुदयात् उदंचत्रो मांचो गलित बहु हर्ष आशु निवहो यथा विस्मर्यासं दुरुपशम पीडा परिभवान प्रभुताधिव्याधि प्रभुता व्याधि प्रसभचलिते मामकहृदि प्रसभचलिते मामकहृदि त्वदीयं तद्रूपं त्वदीयं तद्रूपं परमसुखचिद्रूपमुदयात् परमसुखचिद्रूपमुदयात् उदञ्चत्रोमाञ्चो उदञ्चत् रोमाञ्चो गलित बहुहर्षाशु निवहो गलित बहुहर्षाशु निवहो यथा विस्मर्यासम् यथा विस्मर्यासम् दुरुपशमपीडापरिभवान् दुरुपशमपीडापरिभवान् श्लोक ओम्बतु मरुद्गेहाधीश त्वयि खलु परां कोऽपि सुखिनः भवत् स्नेहिसोऽहम् सुबहु परितप्ते च किमिदम् अकीर्तिस्ते मा भूत् वरदगदभारं प्रशमयन् भवद्भक् तोतम सम जड़िति कुरु मां कम सदा मनन मरुद के हाथीश खलु परांग चोपि सुखिनः त्वाई खलु परांग चोपि सुखिनः भवस्नेही ही भवत् स्नेहि सोऽहम् सुबहु परितप्ते च किमिदम् सुबहु परितप्ते च किमिदम् अकीर्तिस्ते मा भूत् अकीर्तिस्ते मा भूत् वरदगद प्रशमयन् वरदगद प्रशमयन् भवद्भक्तो तं सं भावत भक्तो तम सम जड़िति कुरु मां कम सदा मना जड़िति कुरु मां कम सदा श्लोक अतो की मुख्य इर्भो यो भेहि तवहि करुना यावदुदियत अहम् तवदेवं रहिता विविधार्ता प्रलपिता पुरक्रू ते पादे वरद तवनेष्यामि दिवसान् यथा शक्तिव्यक्तं नतिनुतिनि सेवा विरचयन् किमुत्यैर्भूयोभिः किमुत्यैर्भूयोभिः तव हि करुणा यावद् दीयात् तव हि करुणा यावद्दियात् अहं तावदेव अहं तावदेव प्रहितविविधार्थप्रलपितः प्रहितविविधार्थप्रलपितः पुरकृप्ते पादे पुरकृप्ते पादे वरदत वनेष्यामि दिवसान् वरदत वनेष्यामि दिवसान् यथा शक्तिव्यक्तं यथा ಿವಿ ಮುಕ್ತಾಯ ಪರ್ತನೆ ಶ್ರೀ ಕೃಷ್ಣ ಗೋವಿಂದ ಹರಿ ಮುರಾರೇ ಶ್ರೀನಾಥ ನಾರಾಯಣ ವಾಸು ಶ್ರೀ ಕೃಷ್ಣ ಗೋವಿಂದ ಹರಿ ಮುರಾರೇ ಶ್ರೀನಾಥ ನಾರಾಯಣ ವಾಸು ್ರೀ ಕೃಷ್ಣ ಗೋವಿಂದ ಹರೇ ಮುರಾರಿ ಶ್ರೀನಾಥ ನಾರಾಯಣ ವಾಸುದೇವ ಗೋಪಿಕಾ ಜೀವನ್ಸ್ಮರಣ ಗೋವಿಂದ ಸರ್ವತ್ರ ಗೋವಿಂದ ನಾಮ ಸಂಕೀರ್ತನ ಗೋವಿಂದ ಗೋವಿಂದ ನಾರಾಯಣ ಅಖಿಲ ಗುರು ಭಗವನ್ ನಮಸ್ತೆ ಗೋವಿಂದ ಗೋವಿಂದ